इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। निर्वाचनायोगेन पञ्चराज्येषु विधानसभा निर्वाचनानां घोषणा कृता। मिजोरमे, छत्तीसगढ़े, मध्यप्रदेशे, राजस्थाने, तेलंगानायां च विधानसभा निर्वाचनानि आगामि मासस्य 7तः 30 यावत् कारयिष्यन्ते। प्रधानमन्त्रिणः श्री नरेन्द्रमोदिनः तंजानिया देशस्य च राष्ट्रपति पदासीनायाः सामिया सुलुलु हसन वर्यायाः मध्ये अद्य नवदिल्ल्यां व्यापक विषयेषु द्वैपाक्षिकं सम्भाषणं सञ्जातम्। रक्षामन्त्री राजनाथ सिंह अद्यारभ्य इटली फ्रांस देशयोः 4 दिवसीय यात्रायै प्रतिष्ठते। अपि च इस्राएल हमास संघर्षे मृतकानां संख्या 1100तोप्यधिका जाता इति सूच्यते। अथ वार्ताः विस्तरेण। निर्वाचनायोगेन पञ्चराज्येषु विधानसभा निर्वाचनानां घोषणा कृता। मिजोरमे, छत्तीसगढ़े, मध्यप्रदेशे, राजस्थाने, तेलंगानायां च विधानसभा निर्वाचनानि आगामि मासस्य 7तः 30 यावत् कारयिष्यन्ते। अथ चैतेषु पञ्चराज्येषु मतगणना दिसम्बर 3 विधास्यते। भारतीय निर्वाचनायोगेन पञ्चराज्येषु विधानसभा निर्वाचनानां कार्यक्रमस्य घोषणा विहितास्ति। मिजोरमे नवम्बर 7 एकस्मिन्नेव चरणे मतदानम् आयोक्ष्यते। एतदर्थम् अधिसूचना अस्य मासस्य 13 तिथौ प्रख्यापयिष्यते। छत्तीसगढ़े प्रथमचरणस्य मतदानं नवम्बर 7 द्वितीयचरणस्य च नवम्बर 7 भविष्यति। प्रथमचरणस्य कृते अधिसूचना अस्य मासस्य 13 तिथौ, द्वितीयचरणस्य कृते 21 तिथौ प्रख्यापयिष्यते। अपरत्र च मध्यप्रदेशे नवम्बर 7 आयोक्ष्यमाणस्य मतदानस्य कृते अधिसूचना अक्टूबर 21 तिथौ प्रख्यापयिष्यते। तत्रैव राजस्थाने नवम्बर 23 आयोक्ष्यमाणस्य मतदानस्य कृते अधिसूचना अक्टूबर 3 प्रख्यापयिष्यते। तेलंगानायां नवम्बर 3 एकस्मिन्नेव चरणे मतदानं भविष्यति। राज्ये निर्वाचनस्य अधिसूचना नवम्बर 3 प्रख्यापयिष्यते। नवदिल्ल्यां मुख्य निर्वाचनायुक्तः राजीव कुमारः प्रत्यपादयत् यत् एतेषु पञ्चराज्येषु विधानसभा निर्वाचनानां विशेष महत्त्वम् एतदर्थमप्यस्ति यतोहि एतद्धि आगामि वर्षस्य साधारण निर्वाचनात् पूर्वम् आयोक्ष्यमाणम् अन्तिम विधानसभा निर्वाचनं भविष्यति। अमुना आश्वासितं यत् निर्वाचनायोगः एतेषु पञ्चराज्येषु निष्पक्षं स्वतन्त्रं च निर्वाचनं सुनिश्चितं करिष्यति। अमुना भणितं यत् निर्वाचनायोगेन स्वस्थ, त्रुटिमुक्त, समावेशी मतदातृसूची निर्माणे विशेषरूपेण बलं प्रदत्तमस्ति। एतेषु पञ्चराज्येषु आहत्य 79,600 मितानि विधानसभा आसनानि सन्ति। अथ च 16,000,000,000 मतदातारः वर्तन्ते। एतस्मिन् निर्वाचने प्रायः 60,00,000 मतदातारः ऐदं प्राथम्येन स्वीय मताधिकारस्य प्रयोगं करिष्यन्ति। निर्वाचनायोगेन सर्वेषामपि पञ्चराज्याणां यात्रा विधानपूर्वकं मुख्य निर्वाचनाधिकारिभिः सह जनपदानां राज्याणां च प्रशासनैः साकं केन्द्रस्य राज्याणां च प्रवर्तनाभिकरणैः समं च विस्तारपूर्वकं समीक्षापि विहिता। एतेषु राज्येषु 34,717,17 मितानि आदर्श मतदानकेन्द्राणि रचयिष्यन्ते। 61,600 मितानां मतदानकेन्द्राणां कार्यजातं शारीरिकरूपेण अक्षमाः दिव्याङ्गजनाः सम्भालयिष्यन्ति। सर्वेषु मतदानकेन्द्रेषु न्यूनतम सुविधानाम् अवश्यमेव उपपादनस्य आश्वासनं प्रदत्तमस्ति। मुख्य निर्वाचनायुक्तः प्रावोचत् यत् मध्यप्रदेशे आरक्षित वनक्षेत्रेषु अभयारण्येषु जनजातीय मतदातृजनेभ्यः मतदानकेन्द्राणि रचयिष्यन्ते। एतदपि प्रोक्तमस्ति यत् सी विजिल एप इत्यस्य तन्त्रान्तस्य माध्यमेन कश्चिदपि नागरिकः निर्वाचन सम्बद्ध समस्यायाः सूचनां निर्वाचनायोगाय दातुं शक्नोति। प्रधानमन्त्रिणः श्री नरेन्द्रमोदिनः
तंजानिया देशस्य च राष्ट्रपतिपदासीनायाः सामिया सुलुलु हसन वर्यायाः मध्ये अद्य नवदिल्ल्यां व्यापकविषयेषु द्विपक्षीयं सम्भाषणं जातम्। द्वैपाक्षिके उपवेशनेऽस्मिन् उभावपि नेतारौ द्वैपाक्षिकैः सम्बन्धैः संयुतानां विभिन्नपक्षाणां समीक्षां कृतवन्तौ। सममेव उभयोः देशयोर्मध्ये सामीप्यार्थम् ऐतिहासिकसम्बन्धान् अग्रे सारयितुं च विभिन्नासु नीतिषु चर्चां विहितवन्तौ। उभयोः देशयोर्मध्ये प्रतिनिधिमण्डलस्तरेऽपि वार्ता सञ्जाता। अस्मिन् अवधौ द्वैपाक्षिकसहयोगस्य विभिन्नक्षेत्रेषु अपि चर्चा जाता, यस्यां चर्चायां व्यापारनिवेशौ, रक्षा, सामुद्रिक सुरक्षा, विकाससम्बद्धसहयोगः, उच्चशिक्षायां सहायता, उभयोः देशयोः नागरिकाणां मध्ये दृढसम्बन्धाः च सम्मिलिताः सन्ति। वार्तायाः अनन्तरं तंजानिया देशस्य राष्ट्रपतिना साकं संयुक्तवार्ताहरसम्मेलनं सम्बोधयता प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना उक्तं यत् सम्प्रति भारत तंजानिया देशयोः सम्बन्धानाम् ऐतिहासिकं फलं वर्तते। तस्य कारणमस्ति यत् उभयोः देशयोर्मध्ये प्रचलिता सुदीर्घा पुरातनी मित्रता सम्प्रति सामरिक सहयोग स्तरं प्राप्ता अस्ति। तेनोक्तं यत् अफ्रीकायां तंजानिया देशः विकासस्य विषये भारतस्य सर्वाधिकः समीपवर्ती सहयोगी अस्ति। प्रधानमन्त्रिणा उक्तं यत् भारत तंजानिया देशौ व्यापार निवेश क्षेत्रे महत्वपूर्ण सहयोगिनौ स्तः। अपि च उभावपि देशौ उभयोः पक्षयोः स्थानीय मुद्रासु व्यापार वाणिज्यं संवर्धयितुं विविधासु नीतिषु कार्यं कुर्वन्तौ स्तः। श्रीमोदिना उक्तं यत् भारत तंजानिया देशौ रक्षा क्षेत्रे सहयोगस्य कृते 5 वर्षाणां कार्यनीत्यां साहमत्यं प्रकटितवन्तौ। अनेन माध्यमेन सैन्य प्रशिक्षणे, सामुद्रिक सहयोगे, क्षमता संवर्धने, रक्षा सम्बद्धेषु उद्योग क्षेत्रेषु च सहयोगानां नूतनाः आयामाः सम्मिलिताः भविष्यन्ति। सः प्रसन्नताम् अभिव्यक्तवान् यत् तंजानिया देशेन G20 शिखर सम्मेलनावधौ भारतेन समारब्धे वैश्विक जैवेन्धन संघटने सम्मेलनस्य निर्णयः स्वीकृतः। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंह अद्य प्रभृति 4 दिवसीय यात्रा प्रसंगे इटली देशं, फ्रांस देशं च प्रतिष्ठते। निजदेशद्वयस्य यात्रायाः प्रथमे चरणे रक्षामन्त्री रोम नगर्याम् इटली देशस्य रक्षामन्त्रिणा गुइडो क्रिसेटो इत्यमुना साकं सम्भाषणम् आचरिष्यति। ऐषमो मार्च मासे इटली देशस्य प्रधानमन्त्रिणः भारतयात्रायाः अवसरे उभयोः देशयोः सम्बन्धाः सामरिक साहमत्यस्य शिखर सानौ सम्प्राप्ताः आसन्। यात्रायाः द्वितीये अन्तिमे च चरणे श्री राजनाथ सिंह पेरिस नगरे सशस्त्र सैन्यबलस्य रक्षामन्त्रिणा सेबेस्टियन लेकोर्नो इत्यमुना साकं 5मं वार्षिकं रक्षा सम्भाषणम् आचरिष्यति। भारत फ्रांस देशाभ्यां सद्यः पूर्वमेव सामरिक साहमत्यस्य 25 वर्षपूर्त्यवसरे उत्सवः आमानितः आसीत्। ध्येयमस्ति यत् उभयोः देशयोः मध्ये महत्वपूर्ण औद्योगिक सहयोगं समेत्य गभीराः विस्तृताः च द्वैपाक्षिकाः रक्षा सम्बन्धाः सन्ति। इस्रायेलस्य हमास आतङ्किसमूहस्य च मध्ये प्रवर्तमाने संघर्षे मृतकानां संख्या 1100तोप्यधिका जाता अस्ति। प्रायः 700मिताः इस्रायेल देशीया जनाः मृत्युङ्गताः सन्ति चेत् 400मिताः जनाः गाजा पट्टिकायां पञ्चतां प्रापिताः सन्ति। अस्मिन् संघर्षे पारे सहस्रं जनाः व्रणिताः सन्ति इति आशङ्क्यन्ते। कतिपय क्षेत्रेषु हमास आतङ्किनाम् आक्रमणस्य अनन्तरं ध्वंसावशेषस्य अपाकरणमपि नैव जातमस्ति चेत् क्वचित् युद्धं प्रचलदेव अस्ति। अनेन कारणेनापि मृतकानां संख्या अतोपि समेधितुं शक्नोति। विभिन्नेषु क्षेत्रेषु हमासातङ्किनाम् इस्रायेल देशीय सुरक्षाबलभटानां च मध्ये भयङ्करं युद्धं जायतेतराम्। इस्रायेल सैन्यबलेन सबलं प्रतिपाद्यते यत् अधुना यावत् गाजा पट्टिकायां 800अधिकेषु हमासस्य केन्द्रेषु आक्रमणं कृतमस्ति। एतेषु केन्द्रेषु पूर्वोत्तरस्य बेत् हेनान् इत्याख्ये नगरे विहितं
वायवीयम् आक्रमणम् अपि समाविष्टं वर्तते। अत्रान्तरे संयुक्तराष्ट्रमञ्चेन प्रोच्यते यत् गाजा पट्टिकायां विद्यालयेषु ये शरणापन्नाः सन्ति तेभ्यः सहायता अपेक्षते इति वार्ताः।